कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतेर्ध्रुव नीतिर्मतिर्मम। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अद्युत्थानम् धर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनाय संभवामि युगे युगे। बहूनां जन्मनां अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति स महात्मा सुदुर्लभः। श्री गुरुभ्यो नमः। ओम देशां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धि योगं दं एन माम उपयान्ति ते। हरि ओम। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ओम श्री परमात्मने नमः। वसुदेव सुखं देवं रक्षचानूरवर्धनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम धर्मक्षेत्रे कुरुक्षेत्रे समवेताय युत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय। संजय सुवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्दोनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम्। ये यथा मम प्राप्यन्ते तं स तथैव भजामि अहम्। मम वर्तमानु वर्तन्ते मानुष्य पार्थ सर्वशः यही संस्पर्शजा भोगा दुखयो नय एव ते आदि अंतवन्तः कौन्तेया नाते सूरमते बुधा। थैंक यू। अंतमत्तु फलं तेषां तद्भवत्यल्पमेतषां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। भगवानुवाच व्यवसायात्मिका बुद्धिः एकेह कुरुनन्दना बहुशाकाह्यनन्ताश्च बुद्धयो व्यवसायिनाम्। ॐ धर्मक्षेत्रे कुरुक्षेत्रे समवेदायि उत्सवः मामका पाण्डवश्चैव किमकुर्वद संजया दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदः आचार्यमुपसंगम्य राजामजनमब्रवीत्। वसुदेवसुतं देवं कंसचारूणमर्जनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच तेषां सततयुक्तानां भवन्तः प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयन्ति ते। थैंक यू। ओम अहम् सर्वस्य प्रभो माथा सर्वं प्रवर्तते इति मत्वा वपचन्ते मां मुक्ता भावसमन्विता। अहम् वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। कराग्रे वसते लक्ष्मी कर्मूले सरस्वती कर्मध्ये तु गोविन्दं प्रभाते करदर्शनम्।
धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवा मम का पांडवश्चैव किमकुर्वत संजय संजय उवाच दृष्ट्वा तु पांडवानीकं व्योढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् असोच्यानन्वसोच्यस्त्वं प्रज्ञावादांश्च भाष्यसे कथासूनगतासूंश्च नानुशोचन्ति पण्डिताः ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चात्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसिद्धा पुराणी परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थाप नारदाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे थैंक यू धर्मक्षेत्रे कुरुक्षेत्रे समावेतानि उत्सवः मामकाः पाण्डवश्चैव किम कुर्वत संजय धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे सम्यं वेत युत्सवः मामका पांडव चैव कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मफलहेतुर्भु मा ते सम्भोस्वकर्मणि ॐ धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवा मामका पाण्डवाश्चैव किम कुर्वत संजय यदा यदा हि धर्मस्य ग्लानिर्भवति भारतः अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युदान्तधर्मस्य परात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृत धर्म संस्थापनादाय संभवामि युगे युगे सर्वभूतस्त चात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः क्रोधात् भवति सम्मोह सम्मोह स्मृति विभ्रमः यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् थैंक यू धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवा मामकाः पाण्डवाश्चैव किम कुर्वत संजय धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामः पाण्डवाश्चैव किम् अकुर्वत संजय कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गोस्तव कर्मणि पश्चैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपद पुत्रेण तव शिष्येन धीमता क्लेशो दिगतरस्तेषां अव्यक्तं सप्तचेदशां अव्यक्तैकति दुःखं देवः विरवाप्यति ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मात्परा अनन्येवैन अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटस्य द्रौपदस्य महारथा श्री भगवान् उवाच अनासितः कर्मफलम् कार्यं कर्म करोति यः स सन्यासी च योगी च निरग्निं न चाक्रियः अत्र सूर्य महेशासः भीमार्जुन समायुति
युयुधानो विराथस्य द्रुपदस्य महारथः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थपक्षैतान् समवेतान् कुरुनिति धृतराष्ट्रो उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुक्षवः मामकां पाण्डवाश्चैव किमकुर्वद सञ्जय सञ्जय उवाच धृष्पाडुपाण्डवानीकं योधं दुर्योधनस्तदा या देवी सर्वभूतेषु नमस्तस्ते नमस्तस्ते नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके सर्वाण्ये त्र्यम्बिके गौरी नारायणे नमस्तस्ते नमस्तस्ते नमो नमः श्री भगवानुवाच कुतस्ता कुस्मलमिदं विषमे समुपस्थितं अनार्यजुष्टम स्वर्गम् अकीर्तिकरम् अर्जुन धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सव मामका पाण्डवश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा अहिंसा सत्यम क्रोधस्त्यागः सान्तिपे सुनम् दयापुतेश लोलुप्तम् मार्दवम् हीनचापलम् नैनम् चिन्द्रिन्ति शास्त्राणि नैनम् दहति पावकः न चैनम् कलेदन्त्यपो न शोषति मारुतः अर्जुन उवाच एवम् सततयुक्तानि भक्तास्त्वाम् पर्युपासते ये चापक्षणमव्यक्तम् तेषाम् के योगवित्तमः ओम श्री परमात्मने नमः श्रीमद् भगवद् गीता ध्यानम् ओम पार्थाय प्रतिबोधितं भगवता नारायणेन स्वयं व्यासेन रचितं पुराण मुनिना मध्ये महाभारतं अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनीं अम्बत्वामनुसन्धाने भगवद्गीते भवद्वेषिणीं नमोस्तु ते व्यास विशाल बुद्धे पुल्लारविन्दायत पत्रनेत्र येन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः ब्रह्मध्वनम् ब्रह्महविः ब्रह्माग्नौ ब्रह्मनाहुतम् ब्रह्मेण तेन गन्तव्यम् ब्रह्म कर्म समाधिना न जयते म्रियते वा कदाचित् न्यायम् भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे भक्त्या मामभिजानाति यावन्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् तेषां सततं युक्तानां भजतं प्रीतिपूर्वकं ददामि बुद्धि योगं तं येन मामुपयन्ति ते ओम सतोम स्वर्गमय तमसोम ज्योतिगमय भृत्योम हृदङ्गमय ओम शांति शांति शांति।